ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಈ ಶುಕ್ರವಾರವು ವಿಶೇಷ ಹಾಗೂ ಶುಭಯೋಗವಾದ ವಜ್ರಯೋಗದಲ್ಲಿ ಬಂದಿದೆ. ವಜ್ರಯೋಗದ ದೇವರು ವರುಣ ದೇವರು. ಈ ದಿನ ನಾವು ಶ್ರೀ ದೀಪಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಧನ ಸಂಪತ್ತು ಮತ್ತು ಯಶಸ್ಸು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಮನಸ್ಸಿನ ಹಾಗೂ ಜೀವನದ ಅಂಧಕಾರ ದೂರವಾಗುತ್ತದೆ. ಪಾಪನಾಶವಾಗುತ್ತದೆ. ಅಜ್ಞಾನ ನಾಶವಾಗಿ ಸುಜ್ಞಾನ ದೊರೆಯುತ್ತದೆ. ಸುಮಂಗಳ ಫಲಗಳು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತವೆ. ಸಕಾರಾತ್ಮಕತೆ ವೃದ್ಧಿಯಾಗುತ್ತದೆ. ಧೈರ್ಯವು ಹೆಚ್ಚಾಗುತ್ತದೆ. ಭಕ್ತಿ ಮಾಡಲಿಕ್ಕೆ ಮನಸ್ಸಾಗ್ತದೆ ಮತ್ತು ನಾಯಕತ್ವದ ಗುಣ ಬರ್ತದೆ. ದೀಪಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಬಗ್ಗೆ ಹೇಳುವುದಾದ್ರೆ, ತಾಯಿ ಕಮಲದ ಹೂವಿನ ಮೇಲೆ ನಿಂತುಕೊಂಡಿರುತ್ತಾರೆ ಮತ್ತು ಅವರ ಕೈಗಳಲ್ಲಿ ದೀಪವಿರುತ್ತದೆ. ಪ್ರತಿದಿನ ಮನೆಯಲ್ಲಿ ದೇವರ ಕೋಣೆಯಲ್ಲಿ ಹಾಗೂ ಸಂಜೆಯ ಸಮಯದಲ್ಲಿ ತುಳಸಿ ಕಟ್ಟೆಯ ಬಳಿ ದೀಪವನ್ನು ಹಚ್ಚಿ ನಮಸ್ಕರಿಸಿ. ಹಿಂದಿನ ವಿಡಿಯೋದಲ್ಲಿ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಎಷ್ಟು ಶಕ್ತಿಪೀಠಗಳಿವೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ 51. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶೋಭಾರಾಣಿ. ಶೋಭಾರಾಣಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಈಗ ಯಾವ ಮಾಸ ನಡೆಯುತ್ತಿದೆ? ಎ ಅಧಿಕ ಮಾಸ, ಬಿ ಜ್ಯೇಷ್ಠ ಮಾಸ, ಸಿ ಚೈತ್ರ ಮಾಸ, ಡಿ ಆಷಾಢ ಮಾಸ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ದೀಪಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಶ್ರೀ ದೀಪಲಕ್ಷ್ಮಿಯೇ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. अगाध सम्पूर्ण सरस्समाने गोसर्पिषा पूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे। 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 अगाध सम्पूर्ण सरस्समाने गोसर्पिषा पूरितमध्यदेशे। मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे। अगाध सम्पूर्ण सरस्समाने गोसर्पिषापूरितमध्यदेशे। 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 मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे। अगाधसम्पूर्णसरःसमाने गोसर्पिषापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे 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 अगाधसम्पूर्णसरःसमाने गोसर्पिषापूरितमध्यदेशे। मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे। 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 अगाधसम्पूर्णसरःसमाने गोसर्पिषापूरितमध्यदेशे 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 मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे। अगाधसम्पूर्णसरःसमाने गोसर्पिषापूरितमध्यदेशे। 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 मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे। अगाधसम्पूर्णसरःसमाने गोसर्पिषापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे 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 अगाधसम्पूर्णसरःसमाने गोसर्पिषापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे।